येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। तस्मः वयम् अश्वादिभ्यः फञ् इति जातम्। अश्वादिभ्यः फञ् इति अभवत्। तर्हि अश्वादिभ्यः फञ् यञ्जोश्च अभवत्। रैट्, अश्वादिभ्यः फञ् इति अभवत्। पुंसि इति प्रकृतिविशेषणं, जातस्य गोत्रापत्यं, जातायनः, पुंसि इति किं, जातायापत्यं जातेयः। किं कस्य ध्वनिः आयाति? शिवली म्यूट करोतु। सा कदाचित् ब्लूटूथ कनेक्ट करोति अस्ति इति मन्ये। अस्तु, अत्र अग्रिमं सूत्रमस्ति भर्गात्रैगर्ते इति सूत्रम्। एवमेवं गोत्रविषयः भर्गात् त्रैगर्ते इति तत्र सूत्रं। भर्गात्रैगर्ते, भर्गात् त्रैगर्ते इति द्विपदं सूत्रं। भर्गः तत्र अत्रापि पूर्वसूत्रात् फञ् इति प्रत्ययः अनुवर्तते। विधेयांशः अस्ति फञ्, विधेयांशः फञ्, फञ् प्रत्ययः विधीयते। गोत्रे इति तु अस्ति एव, गोत्रे इति तु पूर्वम् अस्ति। तदनन्तरं पुनः तस्य अपत्यं तद्धिताः इत्यादिकं तत्र तत्सर्वं भवति, तत्सर्वं समानं भवति। इदमपि गणसूत्रम् इति उक्तम्। अर्थात् गणसूत्रे अन्तर्गतमस्ति एतदपि। अन्यं सूत्रं परन्तु गणविषयकमस्ति, गणविषयकमस्ति, गणे आगतमस्ति पूर्वं। त्रिगर्तो नाम भर्गस्य पुत्रः। त्रिगर्तः नाम भर्गस्य पुत्रः, तस्य अपत्यं त्रैगर्तः इति शब्दः। तस्मिन् गोत्रे इति अर्थे, तस्मिन् गोत्रे अर्थात् त्रैगर्तगोत्रे जातः भर्गः, त्रैगर्तगोत्रे जातः भर्गः। त्रैगर्तस्य प्रक्रियां वयम् अनन्तरं पश्यामः। त्रैगर्तस्य तु अनन्तरं भवति। तत्र ऋष्यन्धकवृष्टिकुरुभ्यश्च इति सूत्रम् इदानीम् अग्रे भविष्यति, तत्र तस्य विषये वदति। तर्हि त्रैगर्तः इति शब्दः कथं भवति? त्रिगर्तः, त्रिगर्तो नाम भर्गस्य पुत्रः त्रैगर्तः, त्रैगर्तः तस्मिन् गोत्रे भर्गात् फञ् प्रत्ययः भवति इति अर्थः। तत्र अर्थात् गोत्रे फञ्, तत्र सूत्रार्थः स्पष्टः। तस्मिन् तर्हि भर्गस्य गोत्रापत्यं, परन्तु सः त्रिगर्तगोत्रीयः अपि स्यात्। भर्गस्य गोत्रापत्यम् इत्यर्थे किं भवति? भर्गस्य गोत्रापत्यं, गोत्रे, तस्मिन् गोत्रे इति भर्गशब्दः, भर्गशब्दात् फ इति फञ् प्रत्ययः, फञ् प्रत्ययः भवति चेत् किं भवति? तत्र ञकारः इत् भवति, ञकारः इत् भवति चेत् आदिवृद्धि, तत्र किं भवति? भर्ग इत्यस्य स्थाने भार्ग इति भवति। आयन आदेशः, फञ् प्रत्ययस्य स्थाने आयन आदेशः, भार्ग आयन, भार्गायन, यस्यति च इति अकारलोपः भार्ग्यायन इति रूपं भवति। तर्हि भर्गः फञ्, भर्ग फञ्, आयनादेशः आदिवृद्धि, यस्यति च इति अकारलोपः, सो भार्गायन इति भवति।
भार्गायन इति भवति चेत् तत्र पुनः भार्गायन इत्यस्मात् नकारस्य णत्वं भवति। अट्कुप्पाङ्गनं व्यवायेपि इति सूत्रेण नकारस्य णत्वे भार्गायण इति रूपं भवति। तदेव तत्र उक्तमस्ति भार्गायणः त्रैगर्तः इति। टेक्स्ट् मध्ये अस्ति भार्गायणः त्रैगर्तः इति। भार्गायणः इति त्रिगर्त्रगोर्धीयः इति। यदि सः त्रैगर्तः नास्ति तर्हि भर्गशब्दात् अत इञ् इति सूत्रेण इञ् प्रत्ययः भूत्वा तत्र भार्गिः इति रूपं भवति। भार्गिः अन्यः, भार्गिः अन्यः इति। अन्यः इत्युक्ते त्रैगर्त इतरः इत्यर्थः। त्रिगर्ताद् अन्यः यः त्रैगर्तगोत्रे नास्ति भार्गः अपरः कश्चन तर्हि तस्य तु अपत्यं गोत्रापत्यम् इत्यर्थे अत इञ् इति सूत्रेण इञ् प्रत्ययः भवति। इञ् प्रत्ययः भूत्वा तत्र किं भवति? तत्र तु भार्गिः इञ् भवति चेत् जानीमः, पूर्वं वयं बहुवारं दृष्टवन्तः, भर्ग इञ् भार्ग इञ् भार्गी इति रूपं भवति। तर्हि अग्रे पश्यामः, अग्रे गच्छामः। तर्हि तत्र अग्रिममस्ति शिवादिभ्यो अण् इति सूत्रम्। अग्रिमं सूत्रं शिवादिभ्यो अण् इति सूत्रम्। शिवादिभ्यो अण् इति सूत्रे अत्र एतावत्पर्यन्तं गोत्रे इति निवृत्तम्। एतावत्पर्यन्तं गोत्रापत्यम् इति चलति स्म, गोत्रापत्यम् इति वदति स्म। इदानीं गोत्रे इति अत्र नास्ति, गोत्र इति निवृत्तम्। इत्युक्ते गोत्रापत्यम् इति न, साक्षात् अपत्यम् इत्यर्थे भवति, साक्षात् अपत्यम् इत्यर्थे। अर्थात् कुञ्जादिभ्यः इति सूत्रेण सूत्राद् वयं गोत्रमिति अनुवृत्तिं कृतवन्तः। इदानीं पर्यन्तं कुञ्जादिभ्यो गोत्रे इति, ततः गोत्रे इदानीं पर्यन्तं तत् चलति स्म। तदिदानीं तत्र अत्र समाप्तं, निवृत्तम्। इदानीं गोत्राधिकारः अत्र समाप्तः। केवलं तस्यापत्यम् इत्येव अर्थः भवति इतः परं। तस्यापत्यम् इत्यर्थे गोत्रापत्यम् इति नास्ति। तर्हि षष्ठ्यन्त समर्थ शिवादिगणः, गणपाठं पश्यतु। शिवादिगणः अस्ति। शिवादिगणे पठितशब्देभ्यः किं भवति? शिवादिगणपठितशब्देभ्यः अण् प्रत्ययः भवति। शिवस्य अपत्यं शैवः इति। शिवादिगणपठितेभ्यः शब्देभ्यः उदाहरणं तु शैवः। शैवः इति तु शिवस्य अपत्यम् इत्यर्थे, शिवस्य अपत्यम् इत्यर्थे शिवस्य अपत्यम् इति तत्र अण् प्रत्ययः शिव अण्, नकारस्य लोपः आदिवृद्धि शैव अण्, शैव अण् यस्य दिच अकारलोपः शैव इति उदाहरणम्। गाङ्गः इति अपरं रूपं। गाङ्गः इति गङ्गायाः अपत्यं पुमान्, गङ्गायाः अपत्यं पुमान् गाङ्गः। गङ्गा इति शब्दः, गङ्गा शब्दस्य एक विशिष्टता नाम बहुषु गणेषु गङ्गा शब्दः अन्तर्भूतः अस्ति। केवलं शिवादिगणे बहवः शब्दाः भिन्न गणेषु भवन्ति। तर्हि अत्र गङ्गा शब्दः अपि एवमस्ति, तत्र भिन्न गणेषु भवन्ति, तेन भिन्न रूपाणि अपि भवन्ति तस्य। तर्हि गाङ्गः इति तत्र किं भवति? गङ्गा शब्दात् अण् प्रत्ययः भवति चेत् गङ्गा अ अनन्तरं गाङ्ग अ यस्य चेत् आकारलोपे गाङ्ग अ गाङ्गः। गाङ्ग इति प्रातिपदिकं, गाङ्ग इति प्रातिपदिकात् प्रथमा एकवचने सुप्रत्ययरुक्ते विसर्गे गाङ्गः इति रूपं, शैवः इव। अयं शब्दः तिकादिगणेपि पठितः शब्दः। तिकादिगणेपि अयं शब्दः अस्ति। तिकादिगणेपि अस्ति इति कृत्वा तत्र
किं वदामः, तत्र तिगादिगणेपि अस्ति, तिगादिगणेपि अस्ति इति तत्र किं रूपं भवति, तिकादिभ्यः अत्रैव पश्यतु, तिकादित्वात् भिन्न इति भिन्नप्रत्ययः भवति। तिकादिभ्यो भिन्न इति सूत्रमस्ति। किं सूत्रं? तिकादिभ्यः भिन्न। तद् अभवत् वा अग्रे? तिकादिभ्यः भिन्न अभवत् वा? न, अग्रे भविष्यति। तिकादिभ्यः भिन्न। तर्हि तत्र तिकादिभ्यः भिन्न इति सूत्रेण तत्र ञकारस्य लोपः भवति, फ इत्यस्य आयन आदेशः भवति। तर्हि तत्र आयनि इति भवति। आयनि, फि इत्यस्य इकारः आयनि। तर्हि तत्र किं भवति? गंगा आयनि, गंगा आयनि आदिवृद्धि, गांग आयनि, गांगा आयनि, यस्य इति च इति अकारलोपः, यस्य इति च इति अकारलोपः। तर्हि गांग आयनि, गांगायनि इति रूपं भवति। तदपि गंगायाः अपत्यम् इत्यर्थे गांगायनि इत्यपि शब्दः अस्ति। तर्हि गांगः इत्यपि शब्दः अस्ति, गांगायनि अपि शब्दः अस्ति। तदनन्तरं पुनः इतोपि एकः शब्दः अस्ति। अयं शब्दः शुभ्रादिगणे अपि अन्तर्भूतः अस्ति। शुभ्रादिगणः अस्ति अग्रे। शुभ्रादिगणे अपि अयं शब्दः अस्ति, शुभ्रादिगणे। तेन कारणेन शुभ्रादिभ्यो ठक् इति सूत्रं, शुभ्रादिभ्यश्च इति सूत्रं भवति। शुभ्रादिभ्यश्च, शुभ्रादिभ्यश्च इति सूत्रेण किं भवति? शुभ्रादिभ्यश्च इति सूत्रेण तत्र ठक् प्रत्ययः भवति। ठक् प्रत्ययः भवति चेत् कित् अस्ति, अनन्तरं ठक् प्रत्ययस्य स्थाने एय आदेशः भवति। एय। तर्हि एवं रूपं भवति। गंगा ठक्, ककारस्य इत्संज्ञा, गंगाढ, तस्य पुनः एय आदेशः, गंगा एय, गंगा एय आदिवृद्धि, किति च आदिवृद्धि, कित् अस्ति खलु, कित् अस्ति इति कृत्वा किति च इति आदिवृद्धि। तर्हि किं भवति? गांग, गांगा एय। सो प्रथमं गंगा ठक् प्रत्ययः, कित् ककारः इत्, ठक् प्रत्ययस्य स्थाने आयनेयीनीय सूत्रेण एय आदेशः। सो गंगा एय आदिवृद्धि, गांगा एय, यस्य इति च इति अकारलोपः, यस्य इति च इति अकारलोपः, एवं भवति। गांगेयः इति भवति। अग्रिमं सूत्रं प्रति गच्छामः। अवृद्धाभ्यो नदीमानुषीभ्यः तन्नामिकाभ्यः इति सूत्रम्। अवृद्धाभ्यो नदीमानुषीभ्यः तन्नामिकाभ्यः इति सूत्रं भवति। अवृद्धाभ्यो नदीमानुषीभ्यः तन्नामिकाभ्यः इति। वृद्धसंज्ञा अस्ति। वृद्धसंज्ञा नाम वृद्धिर्यस्य अचाम् आदेः तद्वृद्धम् इति सूत्रम्। वृद्धिर्यस्य अचाम् आदेः तद्वृद्धम्। यस्मिन् शब्दे प्रथमः स्वरः अचामादेः प्रथमः स्वरः वृद्धिवर्णः भवति, इत्युक्ते आ, ऐ अथवा औ यदि भवति, सः शब्दः तस्य शब्दस्य वृद्धसंज्ञा भवति। तद् वृद्धम् इति उच्यते। सः शब्दः वृद्धः। शब्दस्य अपि वार्धक्यं भवति। शब्दः, सः शब्दः अपि वृद्धशब्दः भवति। तर्हि आदौ दीर्घ आकारः ऐकारः औकारः यदि भवति
तर्हि तस्य वृद्धसंज्ञा। तर्हि तादृश वृद्धसंज्ञकशब्दाः अपि सन्ति। यदा उदाहरणं तत्र अस्ति वासवदत्ता इति शब्दः। वा इति अस्ति, वासवदत्ता इति। वा इति दीर्घशब्दः, वा इति प्रथमस्वरः आकारः वृद्धिवर्णः। तेन कारणेन वासवदत्ता इति शब्दः किं भवति, वृद्धसंज्ञकः भवति इति। तर्हि अत्र विरुद्ध इतरशब्दानां विषये वदति, तदेव अवृद्धाभ्यः इति उक्तम्। अर्थात् यस्य वृद्धसंज्ञा अस्ति तान् शब्दान् विहाय इत्यर्थः, ततः इत्यर्थः। अवृद्धाभ्यः वृद्धसंज्ञकेतरशब्देभ्यः इत्यर्थः। अवृद्धाभ्यः, अवृद्धाभ्यः इति अस्ति। अवृद्धेभ्यो नदी मानुषी नामभ्यो, नदी नामक शब्दाः। यदा गंगा यमुना इत्यादि नदी, नदी संज्ञा नास्ति अत्र। युस्त्राख्यौ नदी इति नदी संज्ञा अत्र नास्ति। नदी सामान्य लौकिक गंगा यमुना इत्यादि इत्यादि नदी नाम तन्नामिकाभ्यः इति अस्ति खलु। नदी नामभ्यः, मानुषी नामभ्यः, मनुष्य नाम, मनुष्याणां यानि नामानि भवन्ति तानि मानुषी नाम इति। तर्हि नदी नाम मानुषी नाम च। नदीनां नामवाचकशब्दाः मनुष्याणां, मानुषीणां, स्त्रीणां मानुषीणां नामकाभ्यः शब्दात् किं भवति, अण् स्यात्। अण् प्रत्ययविधायकं सूत्रमेतत्। अण् प्रत्ययविधायकं सूत्रमेतत्। किं भवति तत्र, अण् प्रत्ययः विधीयते। अण् प्रत्ययः विधीयते। तत्र शिवादिभ्यो अण् इति सूत्रात् अण् इति अत्र अनुवर्तते। शिवादिभ्यो अण् क्रमशः उपरि एव अस्ति खलु। 12 क्रमाङ्के शिवादिभ्यो अण् अस्ति, एतत् 13 अस्ति। तेन साक्षात् तत्र अनुवर्तते। पश्यतु, तत्र अन्य अनुवृत्त्यः तत्र भवन्ति। तस्यापत्यं तद्धिताः इत्यादि इत्यादि सर्वं भवति तत्र। सो इदं सूत्रमस्ति। एतद् वस्तुतः ठकः अपवादः इति उक्तं। ठकः अपवादः इत्युक्ते स्त्रीलिङ्गशब्दाः एते। नदीनामवाचकाः सामान्यतः स्त्रीलिङ्गाः। एकः ब्रह्मपुत्रः इति त्यक्त्वा अन्ये सर्वे नदीनामानि स्त्रीलिङ्गनामानि भवन्ति। एकः एव पुरुषः नदी अस्ति, ब्रह्मपुत्रः। अन्ये सर्वे नद्यः, अन्याः सर्वाः नद्यः महिलाः। तत्र समुद्रः पुल्लिङ्गे अस्ति, तेन सद्यः समुद्रं प्रति गच्छति। समुद्रः इति पुल्लिङ्गवाचकशब्दः अस्ति खलु। सागरः इति पुल्लिङ्गशब्दः। नद्यः कुत्र गच्छन्ति, सागरं प्रति गच्छन्ति। एते नदीनाम् एतत् सर्वं यत्र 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 जोडि अस्ति तत्र सर्वत्र पुल्लिङ्ग स्त्रीलिङ्गशब्दानाम् एवमेव आचार्यैः कृतमस्ति इति कदाचित् मम एतेषां सेन्स् आफ् एतत् किं वदामः, एतत् कथं भवति, यदा यदा यत्र यत्र समीपं तिष्ठति, यदा स्थालिका इति स्त्रीलिङ्गे भवति, चषकः इति पुल्लिङ्गे भवति। स्थालिका चषकः सर्वदा समीपे भवति। थालः इति पुल्लिङ्गे भवति, कुञ्चिका इति स्त्रीलिङ्गे भवति। एवं बहवः शब्दाः एतादृशाः सन्ति यत्र सर्वदा संयोगः भवति। एकः पुल्लिङ्गशब्दः भवति, अपरः स्त्रीलिङ्गशब्दः भवति। तर्हि सागरः इति पुल्लिङ्गे अस्ति, नदी इति स्त्रीलिङ्गे अस्ति। परन्तु एका नदी अस्ति पुल्लिङ्गे अस्ति, ब्रह्मपुत्रः, तदपि अस्ति। तत्र स्त्रीलिङ्गशब्दः नास्ति। नदीवाचकशब्दाः सर्वदा किं भवति, स्त्रीलिङ्गशब्दाः भवन्ति। तर्हि स्त्रीभ्यो ठक् इति सूत्रमस्ति पूर्वमेव। स्त्रीलिङ्गशब्देभ्यः तद्धितार्थे अपत्यार्थे ठक् प्रत्ययः तु एकः अस्ति। इतः पूर्वम् अग्रे वयं पठामः। तस्य ठक् प्रत्ययस्य अपवादः एषः इति ठको अपवादः इति अत्र दत्तमस्ति। अवृद्धेभ्यः अर्थात् यत्र यत्र वृद्धसंज्ञा भवति तत्र न भवति। यत्र यस्य शब्दस्य वृद्धसंज्ञा, यदा मानुषी नाम अस्ति वासवदत्ता इति एकं मानुषी नाम अस्ति, परन्तु तत्र किमस्ति, वृद्धसंज्ञा अस्ति तस्य। किमर्थं, तत्र आकारः आदौ अस्ति, वृद्धिवर्णः अस्ति।
तेन कारणेन ततः अयं नियमः न भवति एव। तदनन्तरं अग्रे पश्यामः वयं। सो अवृद्धेभ्यः नदीमानुषी नामभ्यः अण् स्यात् इति ठकः अपवादः। यामुनः, यामुनः इति शब्दः, यामुनः कथं भवति? शब्दः कः? मूलशब्दः यामुनः इत्यस्य मूलशब्दः किं स्यात्? यमुना। यमुना, यमुना इति शब्दः। यमुनायाः अपत्यम् इति, यमुनायाः अपत्यम्। नदीवाची अस्ति, नदीवाची अस्ति चेदपि स्त्री भवितुमर्हति, एवं नास्ति। नद्याः अपत्यम् इति नास्ति तत्र, नदी नामक स्त्री, नदी नाम यस्याः अस्ति तादृशी स्त्री इत्यर्थः। वृद्धसप्तक भिन्न नदी तदा मानुषी अर्थ नदी मानुषी इति तन्नामिकाभ्यः नद्याः नाम यस्याः अस्ति सा, मनुष्याः नाम यस्याः अस्ति सा, नद्याः, नद्याः तु अपत्यं न भवति, नद्याः तु अपत्यं न भवति, तर्हि नदी नामिकायाः इति अर्थः स्वीकरणीयः। नदी नामिकायाः कस्याः अपत्यं? तत्र यमुनायाः, यमुना नाम काचित् महिला, नदी नाम अस्ति, तस्याः नाम नदीवाचकशब्दः अस्ति, तर्हि तस्याः अपत्यम् इत्यर्थे यमुना, यमुना अण्, यमुना अण् नकारस्य लोपः आदिवृद्धि यामुना अ यस्य इति च इति अकारलोपः यामुना इति शब्दः, यामुना। यामुना इति शब्दः, यामुना। तर्हि यामुनः इति शब्दः, यामुनः, यामुनः इति यमुनायाः अपत्यं पुमान्, यामुनः। नार्मदः, नार्मदः, नार्मदः इति नर्मदायाः अपत्यं पुमान्, नर्मदा नाम काचित्, तस्याः अपत्यम्। तत्रैव सेम्, तत्र नर्मदा इति अस्ति, नर्मदा अण् आदिवृद्धि नार्मदा अण् यस्य इति च इति अकारलोपः नार्मद अण् नार्मदा इति शब्दः। चिन्तिता नाम काचित्, कस्यापि चिन्तिता इति अर्थः न स्वीकरणीयः, शब्दः स्वीकरणीयः। चिन्तिता इति या कापि सर्वदा चिन्तां करोति सा चिन्तिता इति किमपि नास्ति, एवं नाम अस्ति चिन्तिता इति कस्यचित्, यदा नामानि भवन्ति, यदा यदा कदाचित् सर्वदा दुःशीला भवति तस्याः नाम तु सुशीला भवितुमर्हति। एवं कदाचित् एषा चिन्तिता अस्ति, कदापि चिन्तां न कृतवती स्यात्, तादृशी चिन्तिता स्यात्, नाम्ना सह एतस्य कापि सम्बन्धः नास्ति। चिन्तितायाः अपत्यं, चिन्तितायाः अपत्यं पुमान् किं भवति? चैन्तितः, चैन्तितः, अण् प्रत्ययः, अण् प्रत्ययः, चैन्तितः, चिन्तिता अ, चिन्तिता अ आदिवृद्धि चैन्तिता, चैन्तिता अ, चैन्तिता अ यस्य इति च इति अकारलोपः चैन्तित अ चैन्तिता, चैन्तितः पुल्लिङ्गशब्दः चैन्तितः। दलप्रयोजनं प्रतिपादयति, दलप्रयोजनं प्रतिपादयति। तत्र अवृद्धाभ्यः इति किं, किमर्थं सूत्रे अवृद्धाभ्यः इति शब्दः, अर्थात् वृद्धसप्तकेतर इति शब्दः किमर्थं? वृद्धसप्तक, तत्र उक्तं वृद्धसप्तक यत्र भवति तत्र तु अयं नियमः न भवति। यत्र पश्यतु, वासवदत्ता इति शब्दः, वासवदत्ता इति शब्दस्य किं भवति? तत्र वासवदत्ता इति शब्दस्य प्रथम अचाम् आदे स्वरः, प्रथमः स्वरः वृद्धिसप्तकः, वा इति वृद्धि, वृद्धिसप्तकः। वृद्धिसप्तकः भवति चेत् तस्य किं भवति? अनेन सूत्रेण
अण् प्रत्ययः न भवति। तर्हि तत्र वृद्धसंज्ञकवर्णेषु वृद्धसंज्ञकशब्देषु अयं नियमः मा भवतु इति कृत्वा तत्र नास्ति। तद् दर्शयितुम् अवृद्धाभ्यः इति उक्तम्। तर्हि तत्र वासवदत्तायाः अपत्यम् इत्यत्र स्त्रीभ्यो ढक् इति ढक् प्रत्ययः भवति। वासवदत्तेयः इति रूपं भवति। वासवदत्तेयः इत्युक्ते वासवदत्तायाः अपत्यं पुमान्। तत्र आदिवृद्धि इति तत्र अस्ति एव, दीर्घवृद्धवर्णः एव अस्ति, वृद्धिवर्णः एव अस्ति। वासवदत्ता ढ प्रत्ययस्य एय आदेशः आयनेयीनीयः इति सूत्रेण। तर्हि वासवदत्त किं भवति? एय वासवदत्त एय वासवदत्तेय इति भवति। अन्यप्रक्रियाः समानाः। एय इति तत्र अग्रे गच्छामः। अपरस्य नदी नदी इत्यादि किम् इति प्रश्नः। नदी मानुषी नाम्ना इति उक्तं खलु। नदी इति किमर्थम् इति, नदी इत्यादि किम् इति, नदी मानुषी इति, नदी मानुषी इति किमर्थम्, नदी इत्यादि इत्युक्ते नदी मानुषीभ्यः इति किमर्थम् इत्यर्थः। तस्य उत्तरम् उक्तं वैनतेयः इति। पश्यतु, वैनतेयः इति प्रत्युदाहरणं। विनता विनता न मानुषी न नदी, नदीवाचकः नास्ति विनता। अनन्तरं विनता साक्षात् विनता मानुषी अपि नास्ति, मानुषी नाम नास्ति तद्। तेन कारणेन विनतायाः इत्यर्थे वैनतेयः, विनता इति गरुडस्य माता, वैनतेयः इत्युक्ते गरुडः। विनतायाः अपत्यं पुमान् वैनतेयः गरुडः। तर्हि तत्र तत्र किं भवति? तत्र आचार्यः वदति तत्र तादृशशब्देभ्यः अण् प्रत्ययः न भवति। प्रत्ययः भवति किं भवति? तत्र वैनतेयः इति रूपं भवति। प्रक्रिया पूर्ववत्, वासवदत्तावत्। वासवदत्त इव आदिवृद्धि, विनता वैनता, ठप् प्रत्ययः एय आदेशः, यस्येति च इति अकारलोपः, वैनतेयः इति रूपं। पुनः तन्नामिकाभ्यः किमर्थम्? अर्थात् यस्य कस्यापि महिलायाः स्त्रियः तन्नाम भवेत्, तत्तु न तु विशेषणं। यत्र नाम भवति तत्रैव भवति, नाम नास्ति चेत् अन्यत्र न भवेत्। यत्र साक्षात् नाम संज्ञा कस्यचित् नाम भवति तत्रैव अयं नियमः भवति, अन्यत्र तु न भवति। तद् दर्शयितुं प्रत्युदाहरणं दर्शितं। शोभनायाः अपत्यं शौभनेयः, शौभनः इति न भवति, शौभनेयः इति भवति। किमर्थं? शोभना इति नाम नास्ति, विशेषणमस्ति। शोभना इत्युक्ते काचित् सुन्दरी स्त्री इत्यर्थः। शोभना, द्रष्टुं सुन्दरी इति शोभना। तर्हि काचित् सुन्दरी अस्ति, शोभना अस्ति, तद् नाम नास्ति। कुत्रचित् यस्याः सौन्दर्यं नास्ति तदा सुन्दरी नास्ति चेदपि शोभना इति नाम स्थापयति, तद् भिन्नम्। अत्र शोभना इति भिन्नः अर्थः। अत्र शोभना इति केवलम् ओरिजिनल् शोभना अस्ति, अर्थात् नाम नास्ति। तर्हि शोभनायाः अपत्यं शौभनेयः एवं भवति। यदि शोभना रियलि शोभना नास्ति परन्तु तस्याः नाम अस्ति शोभना, तर्हि तस्याः अपत्यं कः भवति? शौभनः भवति, अण् प्रत्ययः भवति। शोभना इति नामापि स्थापयितुं शक्नोति खलु। एवं नास्ति शोभना नाम नास्ति इति नास्ति, परन्तु अत्र तथा नास्ति। शोभनायाः अपत्यं शौभनेयः इति अस्ति। तर्हि तत्र एतेषां त्रयाणां शब्दानां जलानां प्रयोजनं प्रतिपादितम्। अवृद्धाभ्यः किं, नदीमानुषीभ्यः इति किमर्थं, तन्नामिकाभ्यः इति किम् इति प्रयोजनं प्रतिपाद्य वयम् अग्रे गच्छामः।
ऋष्यन्धक वृष्णिकुरुभ्यश्च इति सूत्रम्। ऋष्यन्धक वृष्णिकुरुभ्यश्च तत्र ऋषि पुनः अन्धकः गणः अस्ति एक वंशः। ऋषयः मन्त्रद्रष्टारः वासिष्ठः वैश्वामित्रः वसिष्ठः विश्वामित्रः इत्यादयः ऋषयः ऋषिवाचकशब्दाः। शिवादिभ्यो अण् इति सूत्रात् अण् इति अनुवर्तते। अण् विधेयांशः। अनेन सूत्रेण विधेयांशः अण् अस्ति। शिवादिभ्यो अण् इति सूत्रात् अनुवर्तते। ऋषिवाची शब्दः। एकः शब्दः ऋषिवाची, अन्ये सर्वे वंशवाची अस्ति। अन्धकः वंशः, वृष्णि वंशः, कुरु वंशः। तर्हि ऋषिवाचकेभ्यः शब्देभ्यः पुनः किमस्ति? अन्धक वृष्णि कुरु एतेषु वंशेषु वंशजाताः, एतेषु वंशेषु जातः तादृश समर्थ प्रातिपदिकेभ्यः अपत्यार्थे अण् प्रत्ययः भवति। अपत्यार्थे अण् प्रत्ययः। वसिष्ठस्य अपत्यं पुमान् वासिष्ठः, विश्वामित्रस्य अपत्यं पुमान् वैश्वामित्रः। अन्य सर्वं वंशे जातानाम् अस्ति। यदा अन्धकवंशे जातः कश्चन अस्ति श्वभल्कः इति, तस्य अपत्यं श्वाभल्कः। वृष्णि इति वंशः। वृष्णि यदा भगवान् कृष्णः वृष्णिवंशे अस्ति, वृष्णिवंशे जातः अस्ति वसुदेवः। वसुदेवस्य अपत्यमस्ति वासुदेवः, अनिरुद्धः, आनिरुद्धः, एवमेवं भवति। अनिरुद्धस्य अपत्यम् आनिरुद्धः। एवं पश्यामः एकैकं। तत्र पश्यतु, ऋषयः मन्त्रद्रष्टारः। तत्र वसिष्ठशब्दः, वसिष्ठशब्दात् अण् प्रत्ययः अनेन सूत्रेण ऋष्यन्धक वृष्णिकुरुभ्यश्च इति सूत्रम्। ऋष्यन्धक वृष्णिकुरुभ्यः च इति द्विपदं सूत्रमस्ति। चकारग्रहणेन अण् प्रत्ययः अत्र विधीयते। सो वसिष्ठः, वसिष्ठशब्दः, वसिष्ठस्य पुत्रः अपत्यं पुमान् इति वसिष्ठशब्दात् अण् प्रत्ययः भवति। प्रक्रिया तु अत्यन्ता सरला। पूर्वोक्तप्रकारेण प्रक्रिया करणीया। कथम् अण् प्रत्ययः भवति? नकारस्य संज्ञालोपः भवति, अकारः भवति। तर्हि तत्र अनन्तरं वसिष्ठशब्दस्य नित् अस्ति इति कृत्वा तद्धितेष्वचामादेः इति आदिवृद्धि। तर्हि वासिष्ठ आदिवृद्धि भवति चेत् वासिष्ठ यस्य इति च इति अकारलोपः वासिष्ठ, वासिष्ठः इति रूपं भवति। विश्वामित्रस्य अपत्यं पुमान् इत्यत्र वैश्वामित्रः इति रूपं भवति। विश्वामित्रस्य अपत्यमित्यर्थे वैश्वामित्रः, वैश्वामित्रः वि इति भवति। आदिवृद्धि भवति चेत् वै। वैश्वामित्र, वैश्वामित्र वैश्वामित्र इति भवति। अन्धकवंशे जातः कश्चन अस्ति श्वभल्कः इति तस्य नाम। किमस्ति? श्वभल्कः। श्वभल्कस्य अपत्यं पुमान् श्वाभल्कः। श्वभल्कस्य अपत्यं पुमान् श्वाभल्कः। समान प्रक्रिया अण् आदिवृद्धि प्रक्रिया भवन्तः कर्तुं शक्नुवन्ति। इदानीम् अण् इति भवति चेत् इतः परम् अहं न वदामि। बहु अभवत् अण्, अण् बहु अभवत्। इदानीम् अण् भवति चेत् आदिवृद्धि श्वाभल्क श्वाभल्क इति भवति। यदि भवते संशयः अस्ति चेत् मां पृच्छतु। कारणं वारं वारं तदेव वक्तव्यम् इति नास्ति। यदा नित् भवति नित् भवति आदिवृद्धि भवति, कित् भवति चेत् किति च इति आदिवृद्धि भवति। यदा सर्वं समानम्। अनन्तरं यस्य इति च इति अकारः भवति चेत् अन्तिमवर्णः अकारः वा इकारः भवति चेत्
यस्य इति च इति लोपः भवति। एतत् सर्वं वारं वारम् इदानीं न वदामि, तेन किञ्चित् वयं वेगेन अग्रे गन्तुं शक्नुमः। एतत् समापनीयमपि अस्ति खलु अस्माभिः। कियान् कालः अस्ति भो आहत्य तद्धितप्रकरणं समापयितुं? मासत्रये भवति वा? मासत्रये न भवति। कति? 5? कस्य मासं प्रति? अहं न श्रुतवान्, मैक् सम्यक् स्थापयित्वा वदतु। अस्मिन् सत्रे वर्तते तद्धितप्रकरणं, तर्हि डिसेम्बर् तत् भवत्याः कृते, अन्येषां किं सत्रमस्ति? इत्युक्ते सत्र इति षण्मासानाम् अवधिः अस्ति इति भवत्याः कथनम्। अस्तु, चिन्ता नास्ति, वयं यावत् शीघ्रं कुर्मः।